ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षोडशः पाठः गतपाठः प्रवृत्तः। अस्मिन् षोडशे पाठे तत्र लक्षणेत्थम्भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रम् आदौ अस्माभिः पठितं। तत्र अस्य सूत्रस्य अर्थः तु गतपाठे एव दृष्टः आसीत्। यत् लक्षणादिषु अर्थेषु विषयभूतेषु प्रत्यादयः कर्मप्रवचनीयसंज्ञकाः भवन्ति इति। तत्र लक्षणे उदाहरणम् अस्माभिः दृष्टं। वृक्षं प्रति परि अनु वा विद्योतते विद्युत् इति। नाम एकेन वाक्येन त्रीणि उदाहरणानि अत्र दृष्टानि। ततः इत्थम्भूताख्याने उदाहरणं दृष्टं। भक्तः विष्णुं प्रति परि अनु वा। भागार्थे उदाहरणं दृष्टं। लक्ष्मीः हरिं प्रति परि अनु वा। हरेर्भागः इत्यर्थः इति तस्य अर्थः मूले एव उक्तः। ततः वीप्सायाम् उदाहरणं दृष्टं। वृक्षं प्रति परि अनु वा सिञ्चति इति। अत्र कर्मप्रवचनीयत्वस्य प्रयोजनमुक्तम्। अत्र उपसर्गत्वाभावात् न षत्वम् इति। ततः लक्षणादयः अर्थाः यदि गम्यमानाः न भवन्ति तदा तु कर्मप्रवचनीयसंज्ञा न भवति, उपसर्गसंज्ञा भवति। उपसर्गसंज्ञाकारणात् षत्वञ्च भवति। अतः परिषिञ्चति इति इदं रूपं तत्र भवति इति। ततः अग्रिमं सूत्रम् अस्माभिः पठितम्। अभिरभागे इति। अस्य सूत्रस्य अर्थः तत्र दृष्टः। भागवर्जे लक्षणादौ अभिः उक्तसंज्ञः स्यात् इति। तत्र हरिम् अभि वर्तते इति अस्य सूत्रस्य उदाहरणम् अस्माभिः दृष्टम् इति लक्षणार्थे दृष्टं। ततः इत्थम्भूताख्यानार्थे भक्तः हरिम् अभि, वीप्सार्थे देवम् अभिसिञ्चति इति च उदाहरणं दृष्टम्। अभागे तु तत्र उक्तं यत् नाम भागार्थे तत्र कर्मप्रवचनीयसंज्ञा अभि इत्येतस्य न भवति। अतः तत्र अभागे गम्यमाने तु तत्र उपसर्गसंज्ञैव भवति। अतः षत्वमपि भवति। यदत्र मम अभिष्यात् तद्दीयताम् इति अत्र तद् अस्माभिः दृष्टम्। तदनन्तरं तत्र अग्रिमं सूत्रम् अस्माभिः पठितम्। अधिपरी अनर्थकौ इति सूत्रस्य अर्थः दृष्टः। यत् अनर्थकौ अधिपरी इति एतौ यौ स्तः तयोः तत्र कर्मप्रवचनीयसंज्ञा भवति। कुतः अध्यागच्छति, कुतः पर्यागच्छति इति उदाहरणद्वयं दृष्टं। तत्र यदि अधिपरि इत्यनयोः अनर्थकयोः गतिसंज्ञा क्षन्तव्यः कर्मप्रवचनीयसंज्ञा न स्यात् तर्हि क्रियायोगे गतिसंज्ञायाः निवृत्तिः न स्यात्। गतिसंज्ञानिवृत्तिः यदि न स्यात् तर्हि तत्र तन्नाम गतिर्गतौ इत्यनेन सूत्रेण निघातः स्यात्, नाम अनुदात्तत्वं स्यात्। अतः अनुदात्तस्वरः अत्र नापेक्षितः इति कृत्वा गतिसंज्ञायाः एव बाधः कर्मप्रवचनीयसंज्ञया अत्र क्रियते इति मूले एव उक्तम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः पठिताः। तत्र कश्चन पक्षः आदौ उपस्थापितः।
नन्वत्र अधिपर्योः अनर्थकतया सम्बन्धस्य तद्योत्यत्वाभावेन द्योत्यसम्बन्धप्रतियोगित्वरूपकर्मप्रवचनीययुक्तत्वस्य अभावात् न द्वितीया प्रसक्तिः इत्यत आह गतिसंज्ञाबाधादिति इति तत्र उक्तम्। तच्च समाधानम् अस्माभिः पठितमेव। ततः अग्रे व्याख्यात्र उक्तम् अत्र गतिर्गतौ इत्यत्र पदात् इत्यधिकारात् पदात् परत्वसम्पत्तये कुतः इत्युपात्तम् इति भावः। नाम कुतः इति पदम् अत्र गृहीतं पठितम् इति भावः। ततः उक्तम् अत्र प्रभवति परा भवति अनुभवति इत्यादौ प्रादेः इव अर्थान्तरद्योतकत्वाभावे अपि धात्वर्थद्योतकत्वम् अस्त्येव। नाम धात्वर्थद्योतकत्वं भवति। अर्थान्तरद्योतकत्वाभावेन अनर्थकत्वव्यवहारः। नाम कुतः अनर्थकौ एतौ एतादृशस्थले अनर्थकौ कुतः उच्येते इति चेत् अत्र अर्थान्तरद्योतकत्वं नाम अन्यः कश्चन अर्थः न द्योत्यते। अतः अनर्थकत्वव्यवहारः एतादृशानाम् उपसर्गाणां क्रियते इति तत्र तुलना कृता वर्तते प्रभवति परा भवति अनुभवति इत्यादिभिः सह। किमुक्तं प्रभवति परा भवति अनुभवति इत्यादौ प्रादेः इव अर्थान्तरद्योतकत्वाभावे अपि धात्वर्थद्योतकत्वम् अस्त्येव। नाम कश्चन विशिष्टः अर्थः अन्यः अर्थः अत्र न द्योत्यते चेदपि धात्वर्थद्योतकत्वं तु भवत्येव। नाम धातोः यः अर्थः वर्तते तं धातोः अर्थं तु द्योतयन्ति एतादृशाः उपसर्गाः ये अनर्थकत्वेन प्रयुज्यमानाः भवन्ति अथवा विशिष्टम् अर्थान्तरं तत्र न विवक्षितं भवति अथवा तेषां प्रयोगद्वारा तत्र विशिष्टः अन्यः कश्चन अर्थः तत्र प्रयुक्तः न भवति इति व्याख्यायाम् एतावत् पर्यन्तः विषयः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे तत्र कारकप्रकरणस्य षोडशः पाठः गतपाठः सम्पन्नः। तत्र अधुना तावत् कारकप्रकरणस्य अस्माकं क्रमे सप्तदशः पाठः आरब्धो भवति। सप्तदशे पाठे अस्मिन् तत्र तदेव अधिपरीयनर्थकौ इत्यत्र एव अस्माभिः अग्रे पठनीयं वर्तते। तत्र प्रसङ्गः प्रचलति नाम अनर्थकाः एते प्रादयः ये वर्तन्ते ते धातोः अर्थमेव द्योतयन्ति। तत्र उक्तमेव व्याख्यात्र गतपङ्क्तौ अर्थान्तरद्योतकत्वाभावेन अनर्थकत्वव्यवहारः। नाम एभिः विशेषेण अन्यः कश्चन अर्थः न द्योत्यते अतः कृत्वा एव अनर्थकत्वम् इति व्यवहारः उच्यते। तद् क्वचित् नाम धातोः एव अर्थं पोषयन्ति एते प्रादयः अथवा उपसर्गत्वेन उपस्थिताः भवन्ति ये प्रादयः ते। तत्र अग्रे भाष्यस्य पङ्क्तिः उक्तं च भाष्ये अनर्थान्तरवाचिनौ धातुना उक्तक्रियाम् एव आहतुः इति। इदानीम् अत्र अनर्थान्तरवाचिनो नाम न अर्थान्तरवाचिनं नाम एतौ एषा पङ्क्तिः या भाष्यस्य एषा पङ्क्तिः यत्र उक्ता वर्तते खलु सा पङ्क्तिः अधिपरीय अनर्थकौ इति सूत्रे भाष्ये एव वर्तते।
तत्र उक्तं वर्तते इदं नाम अनर्थान्तरवाचिनौ नाम कस्यचित् अन्यस्य अर्थस्य वाचिनौ न भवतः अधिपरी इत्येतौ धातुना उक्तक्रियामेव आहतुः नाम धातुना या क्रिया उच्यते अर्थात् धातोः यः अर्थः एवं खलु तं क्रियारूपम् अर्थम् एव एतौ अधिपरी आहतुः इत्युच्यते। आहतुः अर्थात् द्योतयतः। तत्र मया ह्यः अत्र सम्यक् न विगृहीतं गतपाठे मया किमुच्यमानमासीत् क्रियाम् एव अहेतुः न तथा न शुद्धमेव अस्ति इदम् आहतुः तत्र नाम ब्रुव व्यक्तायां वाचि इति धातोः आहतुः आहुः एवं रीत्या रूपाणि भवन्ति खलु तत्र सूत्रम् अग्रे पठिष्यते अस्माभिः ब्रुवः पञ्चानामादित आहो ब्रुवः इति अग्रे पठिष्यते तिङन्तेषु अतः आह इति आदेशः भवति द्विवचने आहतुः इति भवति अर्थात् कथयतः इतोपि तत्र कैयटः कथयति व्याख्यायां भाष्यव्याख्यायाम् आहतुः अर्थात् द्योतयतः इत्यर्थः तत्र धातुना उक्तक्रियाम् इत्यत्रापि तत्र कैयटः कथयति सामर्थ्यावगतविशेषां धातुनोक्तान् क्रियाम् इत्यर्थः प्रकरणाद्यनुसारं सन्दर्भानुसारं धातोः या क्रिया भवति तत्र धातौ विद्यमानां क्रियामेव आहतुः नाम कथयतः एतौ अधिपरी इति उपसर्गौ इति भावः समीचीनम् अथवा अधिपरी इति एतौ इति एतद्द्वयं शब्दस्वरूपम् इति अर्थः समीचीनं ततः तत्र अग्रे कथयति व्याख्याता एवञ्च क्रियायोगाभावात् गतित्वस्यापि न प्रसक्तिरिति शङ्का निरस्ता अत्र क्रियायोगः नास्ति अतः गतित्वमेव नास्ति गतित्वं न वक्तुं शक्यते इति यदि केनापि शङ्का क्रियते तर्हि सा तादृशी शङ्का अपि अत्र निरस्ता इति उच्यते इति एतावान् विशेषः अस्मिन् सूत्रे भवति इदानीं वयम् अग्रिमं सूत्रं पठामः अग्रिमं सूत्रं वर्तते एवं सुः पूजायाम् इत्यस्ति तत्र सुः इति प्रथमाविभक्तेः एकवचनान्तं भवति पूजायाम् इति च सप्तमी विभक्तेः एकवचनान्तं भवति सम्यक् तत्र कर्मप्रवचनीय इति शेषः व्याख्याता कथयति कर्मप्रवचनीय इति शेषः नाम सुः इति कर्मप्रवचनीयः भवति इति भावः कुतः यतोहि कर्मप्रवचनीयाः इति अर्थः अथवा इति अधिकारः अत्र अनुवर्तते अतः एवं खलु तत्र मूले स्पष्टः विषयः अस्ति इति कृत्वा सूत्रार्थः नोक्तः वस्तुतः पूजायाम् अर्थात् प्रशंसायाम् अथवा सम्मानने गम्यमाने तत्र सु इति यः शब्दः तस्य कर्मप्रवचनीयसंज्ञा भवति इति सूत्रस्य अर्थः अत्र ज्ञातव्यः व्याख्यात्रापि शेषपूर्णेन सूत्रार्थः उक्तः कर्मप्रवचनीय इति शेषः अर्थात् सुः इति पूजायां गम्यमानायां कर्मप्रवचनीयसंज्ञकः भवति इति ततः सुसिक्तं सुस्तुतम् इति उदाहरणद्वयं प्रदत्तम् अत्र सुसिक्तं नाम सम्यक्तया सिक्तं सुस्तुतम् अर्थात् समीचीनतया
स्तुतं स्तुतिः कृता इति अर्थः। तदेव प्रकृते व्याख्याता कथयति अत्र सोः कर्मप्रवचनीयत्वे प्रयोजनमाह। सु इत्येतस्य कर्मप्रवचनीयसंज्ञायां किं प्रयोजनं कथयति। अनुपसर्गत्वान् नश इति मूले पश्यन्तु। तदेव उक्तं खलु, अनुपसर्गत्वान् नशः इति नाम उपसर्गात् सुनोति सुपति इत्यनेन इति शेषः इति व्याख्यात्र स्पष्टम् उक्तं। नाम एतेन सूत्रेण षकारः न भवति, नाम सिक्त् इत्यस्य सकारस्य षत्वं न भवति, स्तुत इत्यस्य सकारस्य चापि षत्वं न भवति, अन्यथा सुषिक्तं सुष्टुतम् इति अनिष्टं रूपं भवति स्म। परन्तु पूजार्थे गम्यमाने एव, पूजार्थस्तु यत्र गम्यमानः न तत्र उच्यते पूजायां किम् इति। तत्र उच्यते मूले उक्तं खलु, सुषिक्तं किं स्यात् तवात्र। अत्र पूजार्थः गम्यमानः नास्ति। व्याख्याता कथयति सुना पूजायां नित्यं प्रतीतेः प्रश्नः। एवं खलु, सु इत्यनेन, सुना अर्थात् सु इत्यनेन पूजायां नित्यं प्रतीतेः, नाम पूजायाः प्रतीतिः भवत्येव खलु। अतः सुषिक्तं किं स्यात् तवात्र इति कथयति। त्वया सम्यक् सिक्तं, किन्तु अत्र अस्मिन् सुसेके कृते सति सेक्तुः तव किं न किञ्चिदपि इत्यर्थः। कस्यचित् कृते उच्यमानं वाक्यम् इदं वर्तते। नाम त्वया सम्यक्तया सिक्तं, नाम सर्वत्रापि जलेन सेचनक्रिया कृता, परन्तु एषा सेचनक्रिया व्यर्था इति। नाम अपेक्षा नासीत्। एतादृशः प्रसङ्गः तदा वक्तुं शक्यते यथा क्षेत्रे जलं देयम् आसीत्, परन्तु समयेन दत्तं, तावता वृष्टिः जाता, वृष्टेः अनन्तरं सः जलसेचनक्रियां कुर्वन् अस्ति। तर्हि किं प्रयोजनं? किमपि प्रयोजनं नास्ति। त्वया क्रिया सा सम्यक् कृता, परन्तु प्रयोजनं नास्ति। अतः न किञ्चिदपि इत्यर्थः। नाम तवत्र किं सुषिक्तं किं स्यात् तवात्र इत्युच्यते मूले। किम् अत्र नाम प्रयोजनं नास्ति इति, न किञ्चिदपि अत्र अस्ति इत्यर्थः इति उक्तं खलु व्याख्यायां। कथयति क्षेपोऽयमिति मूले उक्तं खलु। क्षेपोऽयं नाम अत्र पूजा नास्ति, अर्थात् सम्माननं नास्ति, परन्तु क्षेपः वर्तते, नाम निन्दा वर्तते इति। एवं खलु कथयति निन्दात्र गम्यते इत्यर्थः। अत्र निन्दा गम्यते, कुतः? सेकक्रियाकर्तुः पूज्यत्वे गम्ये एव अत्र कर्मप्रवचनीयत्वं, नान्यथा। एवं खलु, अत्र तु सेकक्रियाकर्तुः पूज्यत्वं नास्ति। मानवः कथयति तदभावे उपसर्गात् सुनोति इति षत्वमिति भावः। अतः षत्वं भवत्येव। अतः षत्वम् अस्ति मानवः इति दृष्ट्वैव तत्र निर्णयः अस्माभिः कर्तुं शक्यते। अत्र अस्मिन् स्थले तन्नाम सम्माननं वर्तते, अस्मिंश्च स्थले गरः अथवा निन्दा वर्तते इति, क्षेपः वर्तते इति कश्चन विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रे सूत्रं भवति अतिरतिक्रमणे च इत्यस्ति। आदौ पदच्छेदः ज्ञेयः। अतिः इति प्रथमान्तं पदं वर्तते, प्रथमाविभक्तेः एकवचनान्तं भवति। अतिक्रमणे इति सप्तमी विभक्तेः एकवचनान्तं भवति। सप्तमी विभक्तेः एकवचनस्य
इदं क्रियापदं क्षन्तव्यः पदं भवति। च इति अव्ययपदं भवति। व्याख्याता कथयति चकारात् पूजायाम् इति समुच्चीयते। कर्मप्रवचनीयाः इति अधिकारस्तु अस्ति एव, तत्रैव पूजायाम् इत्यस्यापि अत्र स्वीकरणं क्रियते अनुवृत्त्या। इत्याह पूजायां चेति मूले सूत्रार्थः द्रष्टव्यः। तत्र उच्यते अतिक्रमणे पूजायां च अर्थद्वयमस्ति। अधुना अत्र अतिक्रमणार्थः एकः, पूजार्थश्च अपरः। अतिक्रमणे पूजायां च अतिः कर्मप्रवचनीयसंज्ञः स्यात्। अतिरिति अतिः नाम अथवा अति इति शब्दस्वरूपं कर्मप्रवचनीयसंज्ञकं भवति इति। तत्र अर्थद्वयोपेतम् एकमेव उदाहरणं प्रस्तौति। व्याख्याता कथयति अतिक्रमणम् उचिताद् आधिक्यं, नाम उचितं यद्भवति तस्मात् आधिक्यं यद्भवति तद् अतिक्रमणम् इत्युच्यते। कथयति अतिदेवान् कृष्ण इति मूले उदाहृतं खलु। कथयति प्रपञ्चसंरक्षणविषये देवेभ्यः अधिकः कृष्णः इत्यर्थः। यतोहि देवाः सामान्याः, कृष्णादपेक्षया अवराः, उत्तमगुणवन्तः, नाम तेषां तावत् सामर्थ्यं नास्ति यत् प्रपञ्चस्य रक्षणं ते कुर्युः। परन्तु कृष्णः महान् योगी, महापुरुषः, सः तु तत्र अधिकः वर्तते। अतः अत्र प्रकृते अतिक्रमणार्थः वर्तते। कथयति देवानां पूज्य इति वा, देवानां पूज्यः। तत्र पूजार्थं यदा स्वीकुर्मः तदा अस्य एव अयमपि अर्थः भवति। कृष्णः देवानां पूज्यः वर्तते, नाम सम्माननीयः वर्तते, नाम तावान् महान् अस्ति सः। अतः अग्रे कथयति आद्ये अर्थे कुगतिप्रादयः इति समासो न। अत्र आद्ये अर्थे कुगतिप्रादयः इत्यनेन सूत्रेण समासः न भवति, अतिक्रमणार्थे इति भावः। अग्रे उच्यते स्वदीपूजायाम् इति नियमात्। नाम तत्र समासः न भवति। स्वदीपूजायां तत्र कुगतिप्रादयः इत्यत्र सौनागवार्तिकमिदं दृश्यते भाष्ये। न पूजनात् इति समासान्तप्रतिषेधः इति उच्यते। नाम तत्र समासान्तप्रतिषेधात्मकम् इदं भवति। अन्यत्रापि नाम तत्र न पूजनात् इत्यत्रापि इदं वार्तिकं दृश्यते, परन्तु कुगतिप्रादयः इत्यत्रापि सौनागवार्तिकत्वेन इदं दृश्यते स्वदीपूजायाम्। आद्ये अर्थे कुगतिप्रादयः इत्यनेन समासो न भवति। कुतः न भवति इति चेत् सु अति इति एतद्वयं पूजार्थे यदा भवति तदा एव तत्र समासत्वं प्राप्नुवन्ति इति नियमकारणात् प्रकृते समासः नास्ति इति। कुतः? यतोहि पूजार्थः अत्र नास्ति, पूजार्थे एव तत्र समासः इति। कुगतिप्रादयः इत्यत्र सौनागवार्तिकत्वेन पठितमिदं वार्तिकम्। वस्तुतः न पूजनात् इत्यत्रापि स्वदीपूजायाम् इत्यपि उच्यते। तत्र अर्थभेदः इति चिन्तयामि। तत्र समासनिषेधः प्रसङ्गः नास्ति, तत्र तु न पूजनात् इत्युच्यते खलु। नाम पूजार्थवाचकात् शब्दात् समासान्तः प्रत्ययः न भवति इत्युच्यते, एवं खलु। अतः तत्र तु समासान्तस्य निषेधः उच्यते, तदेव। अतः इदं वार्तिकमपि तत्र पठ्यते। स्वदीपूजायाम् इति तत्र काशिकायां
सुराजा अतिराजा सुगौः अतिगौः अतः इमानि एव उदाहरणानि तत्र उपस्थाप्यन्ते। समासनियमनविषये अपि स्वधीपूजायाम् इति वार्तिकम् अस्ति वा इति कुगतिप्रादयः इत्यत्र दृष्टं यदा तदा तत्र सौनागवार्तिकत्वेन इदं दृष्टम्। अर्थविषये तु इतोपि चिन्तनं कृतं, परन्तु व्याख्यातुः नियमानुसारं यदि व्याख्यातुः विवरणानुसारं यदि पश्यामः, सः किं कथयति, आद्यर्थे कुगतिप्रादः इति समासो न भवति। कुतः न भवति? स्वधीपूजायां नाम सु अपि च अति इत्यनयोः द्वयोः तदैव समासः यदा पूजार्थकत्वेन एतौ द्वौ प्रयुक्तौ भवतः नान्यथा इति व्याख्यातुः विवरणेन तु इदं ज्ञायते। अतः स्वधीपूजायाम् इति तत्र भाष्ये सौनागवार्तिकत्वेन यत् पठितं तस्य अर्थविस्तारार्थं तु भाष्यमेव अस्माभिः द्रष्टव्यं। कुगतिप्रादयः इत्यत्रापि एतादृशः विषयः कश्चन एतादृशं वार्तिकं किञ्चन उक्तं वर्तते, अतः तद्भिन्नं स्याद् वा इति अहं चिन्तयामि। विशेषेण तु न पूजनात् इति सूत्रपठनवेलायाम् अग्रे अनुपदमेव स्पष्टीभविष्यति। कथयति, द्वितीये तु अनभिधानान् नेत्याहुः, नाम द्वितीये अर्थे तु समस्तप्रयोगः न दृश्यते, पूजनार्थे गम्यमाने, अतः समस्तप्रयोगत्वेन अभिधानं नास्ति इति कृत्वा समासः न भवति इति आहुः इति कथयन्ति केचन इति भावः। समीचीनम् इति अतिरतिक्रमणे च इति सूत्रगतः कश्चन विशेषः। इदानीम् अग्रिमं सूत्रम् अत्र वयं पठामः। अग्रिमं च सूत्रं भवति एवं, व्याख्याता तत्र इङ्गितं करोति, अपिः पदार्थः, मूले पश्यामश्चेत् अपिः पदार्थसम्भावनान् ववसर्गकर्ह समुच्चयेषु इति। तत्र अपिः इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। पदार्थसम्भावनान् ववसर्गकर्ह समुच्चयेषु इति द्वितीयं पदं भवति, सप्तम्यन्तं। व्याख्याता विग्रहं करोति द्वितीयस्य पदस्य। पदार्थश्च सम्भावनश्च अन्ववसर्गश्च गरः च समुच्चयश्च इति द्वन्द्वः। कीदृशः द्वन्द्वः? इतरेतरयोगद्वन्द्वः वर्तते। एवं खलु, पदार्थसम्भावनान् ववसर्गगरः समुच्चयाः तेषु, पदार्थसम्भावनान् ववसर्गगरः समुच्चयेषु इति एवं रीत्या तत्र विग्रहः क्रियते। कथयति अग्रे व्याख्या, अत्र किं किम् अनुवर्तते तदपि द्रष्टव्यम्। अत्र केवलः अधिकारः एव अनुवृत्त्या लभ्यते, कर्मप्रवचनीयाः तावदेव। ततः किं कथयति व्याख्याता इति चेत्, येषु द्योतकतया विद्यमानः अपिः, ये अर्थाः अत्र उक्ताः वर्तन्ते, ते अर्थाः यदा द्योत्यन्ते अपि इत्यनेन, तदा अपि इत्येतस्य कथयति विद्यमानः अपि कर्मप्रवचनीयः इत्यर्थः, नाम कर्मप्रवचनीयसंज्ञकः भवति। तदाह एषु इति मूले पश्यन्तु। येषु द्योत्येषु अपि उक्तसंज्ञः स्यात्, येषु अर्थेषु द्योत्येषु अपि इत्येतस्य उक्ता संज्ञा भवति, नाम उक्तसंज्ञः भवति, नाम कर्मप्रवचनीयसंज्ञः एषः भवति इति भावः। समीचीनम्। अस्तु, तर्हि प्रकृते अत्र अग्रे उदाहरणानि द्रष्टव्यानि वर्तन्ते। अत्र चत्वारः अर्थाः अस्माभिः दृष्टाः।
क्रमशः तेषाम् अर्थानां स्पष्टीकरणम् उदाहरणपूर्वकम् अपि अस्माभिः प्राप्स्यते एव। पदार्थान् किमुक्तं पदार्थसम्भावनान् सर्गग्रहः समुच्चयेषु। पदार्थः इति एकः अर्थः, सम्भावनः इति द्वितीयः अर्थः, अन्ववसर्गः इति तृतीयः अर्थः, गर्हः इति चतुर्थः अर्थः, समुच्चयः इति पञ्चमः अर्थः। पदार्थः, सम्भावनः, अन्ववसर्गः, गर्हः, समुच्चयः, पञ्च अर्थाः अत्र वर्तन्ते। तेषु अर्थेषु विद्यमानः अपि यः तस्य कर्मप्रवचनीयसंज्ञा भवति। एवं खलु? एवं तर्हि प्रकृते अत्र उदाहरणानि क्रमशः द्रक्ष्यन्ते अस्माभिः। व्याख्याता अग्रे किं कथयन्नस्ति इति पश्यामः। अप्रयुज्यमानस्य पदान्तरस्य अर्थः पदार्थः। पदार्थ इत्यस्य शब्दस्य अर्थः ज्ञेयः। पदस्य अर्थः पदार्थः इति सामान्येन कथयामः खलु, परन्तु अत्र विशिष्य कश्चन अर्थः विवक्षितः। कः? अप्रयुज्यमानस्य पदान्तरस्य अर्थः पदार्थः भवति इति। तद्योतकम् अपि उदाहरति, नाम तादृशद्योतकं, नाम तादृश अर्थद्योतकः यः अपि इति शब्दः तस्य तत्सम्बद्धम् उदाहरणं प्रस्तौति इति भावः। सर्पिषोऽपि स्यादिति मूले उक्तं खलु, सर्पिषोऽपि स्यात्। अप्रयुज्यमानस्य पदान्तरस्य अर्थः पदार्थः इति बुद्धौ स्थापनीयम्। एवं खलु? तदेव अत्र नाम किमुदाहृतं? सर्पिषोऽपि स्यात् इति। कोऽर्थः? व्याख्याता कथयति, यत्र अतिदौर्लभ्यात् अत्यल्पम् आज्यं भुञ्जानेभ्यः दीयते, नाम आज्यं नाम घृतम् अथवा सर्पिः अल्पं वर्तते, अतः तत्र अतिदौर्लभ्यात् नाम दुर्लभतया यत्र लभ्यते तत्र अस्ति, परन्तु किञ्चित् अस्ति, अतः अत्यल्पम् आज्यं नाम अतीव न्यूनं घृतं भुञ्जानेभ्यः नाम ये खादन्तः सन्ति तेभ्यः दीयते। तद् उपहासार्थम् इदं वाक्यं, तत्र उपहासाय इदं वाक्यं प्रयुज्यते। एवं खलु? सर्पिषोऽपि स्यात् इति वा न वा? नाम तत्र किञ्चित् घृतं भवितुमर्हति। घृतं नास्ति चेत् घृतस्य एकः बिन्दुः वा भवतु, एकः बिन्दुमात्रं घृतं वा तत्र भवितुमर्हति। एवं खलु? नाम भोक्ता यः वर्तते तस्य कृते किञ्चिदेव घृतं प्रदत्तं, तस्य उपहासकरणाय एतादृशं वाक्यं तत्र प्रयुज्यते। अत्र तदेव अप्रयुज्यमानस्य पदान्तरस्य अर्थः विद्यमानः वर्तते। एवं खलु? सर्पिषोऽपि स्यात् नाम तत्र अपि इत्यनेन तत्र घृतस्य अल्पतया किञ्चित्त्वम् उक्तम्, अपि च कश्चन उपहासविशेषः अपि तत्र कृतः वर्तते इति भावः। सम्यक्। एतेन अस्माकम् इदमपि अत्र अयमपि एकः परिचयः भविष्यति, यत् अपि इति शब्दस्य कथं विभिन्नाः अर्थाः शक्यन्ते इति। कथयति, अत्र अपेः कर्मप्रवचनीयत्वे प्रयोजनमाह अनुपसर्गत्वान्नश इति मूले कथयति। अनुपसर्गत्वान्नशः केन? उपसर्गप्रादुर्भ्यामस्तिर्यच्परः इति एकं सूत्रं खलु। अथ एतेन सूत्रेण स्यात् इति क्रियापदस्य सकारस्य षत्वं न भवति। कुतः? कर्मप्रवचनीयसंज्ञया अपि इत्येतस्य उपसर्गसंज्ञायाः बाधः कृतः। उपसर्गत्वमेव यदि न स्थितं
तर्हि तत्र उपसर्गत्वं निमित्तीकृत्य षत्वमपि तत्र न भवति, उपसर्गप्रादुर्भ्यामस्त्रियच् परः इत्यनेन। अन्यथा सर्पिषोऽपि स्यात् इति अनिष्टं रूपं भवति स्म, रूपं तु अपेक्षितं, सर्पिषोऽपि स्यात् इत्येव। सम्यक्। अग्रे कथयति, अपि द्योत्यं पदार्थं विशदयितुमाह सम्भावनायां लिङिति। मूले उक्तं खलु, सम्भावनायां लिङ्केन उपसंवादाशङ्कयोश्च। नाम प्रकृते सर्पिषोऽपि स्यात् इत्यत्र अपि इत्यनेन सह स्यात् इति यत् क्रियापदं दृश्यते उदाहरणे, तत् क्रियापदं लिङ्लकारे भवति। एवं खलु, लिङ्लकारे तत् क्रियापदं वर्तते। अतः तत्र सम्भावनायां गम्यमानायाम् अत्र लिङ्लकारः प्रयुक्तः वर्तते। तद् स्पष्टतार्थमुक्तं। सम्भावनायां लिङ् उपसंवादाशङ्कयोश्च कथयति इति सूत्रे उपसंवादाशङ्कयोर्लिङ् इति पठितवचनेन इति शेषः इति। तत्र आशङ्का उत्कटान्यतरकोटिकाशङ्का, सम्भावना एव इति भावः, सा च प्रकृत्यर्थगता भवति। प्रत्ययानां प्रकृत्यर्थान्वित स्वार्थबोधकत्वव्युत्पत्तेः। अस्धातोश्च भवनम् अर्थः, अस्भुवि इत्युक्तेः, भवनं च सत्ता, भूसत्तायाम् इत्युक्तेः। कथयति, ततश्च सम्भावना विषयीभूतभवनार्थकाद् अस्धातोः कर्तरि लिङि श्नसोरल्लोपे यासुडागमादौ स्यादिति रूपं भवति इति भावः। कथयति, तेन सम्भावनाविषयभवनाश्रयः कर्ता अवगतः, सः च कर्ता कः इत्याकाङ्क्षायां प्रकरणात् औचित्यात् सर्पिषः इति अवयवषष्ठीबलात् च बिन्दुः इति गम्यते। तम् एव अपिशब्दः द्योतयति। नाम सर्पिषः बिन्दुः यः वर्तते तम् अपिशब्दः द्योतयति। सः च बिन्दुः अपि शब्दद्योत्यः कर्ता। प्रकृत्यर्थे सम्भावनविषये भवने स्वस्य बिन्दोर्दौर्लभ्यात् तदेव दौर्लभ्यं पुरस्कृत्य अन्वयति। परस्परम् अन्वयः उच्यमानः वर्तते उदाहरणे सूक्ष्मते। सम्भावनाविषयत्वबोधे दौर्लभस्यापि सम्भावनाविषयतया अनुभवसिद्धत्वात् तदिदं दौर्लभ्यमपि अपिशब्दो द्योतयति। नाम बिन्दुमपि अपिशब्दः द्योतयति, दौर्लभ्यमपि अपिशब्द एव द्योतयति। एवञ्च बिन्दोः कर्तृविशेषरूपेण, नाम घृतस्य बिन्दुः यः वर्तते सः कर्तृरूपः अत्र वर्तते। द्योत्य उक्तदौर्लभ्यसम्बन्धेन च स्यात् इत्यत्र अन्वयः, तदाह तस्याः एवेति कथयति। सम्भावनायां लिङ् इत्युच्यते खलु, तस्याः एव विषयभूते भवने कथयति, कर्तृदौर्लभ्यप्रयुक्तं दौर्लभ्यं द्योतयन्नपि शब्दः स्यात् इत्यनेन सम्बध्यते इति। स्यात् इत्यनेन सह तस्य सम्बन्धः वर्तते। नाम कथम् अत्र सम्बन्धः वर्तते इति उच्यमानं वर्तते। तस्याः एव इति, नाम सम्भावनायाः एव इति। अत्र उपसंवादाशङ्कयोश्च इत्यस्य सूत्रस्य चिन्तनं किञ्चित् क्रियते इति। तत् सूत्रम् अग्रे पठिष्यते अस्माभिः। एवं खलु, तत्र उच्यते उपसंवादः परिभाषणम् इत्यस्ति। अतः तत्र काशिकायाम् उक्तम् उपसंवादः परिभाषणं कर्तव्ये पणबन्धः। यदि मे भवान् इदं कुर्यात् अहम् अपि भवते इदं दास्यामि इति कारणतः कार्यानुसारं तर्कः उत्प्रेक्षा आशङ्का। उपसंवादे आशङ्कायां च गम्यमानायां छन्दसि विषये लेट् प्रत्ययो भवति इति तेन सूत्रेण उच्यते। सम्यक्। लेटः प्रसङ्गः तु अत्र न चर्चितः व्याख्यातः, परन्तु प्रकृते सम्बन्धः कथं वर्तते इति उच्यमानं वर्तते। तद् व्याख्यातात् मूले तु
सरलतया एकया पङ्क्त्यैव उक्तं। यदि व्याख्यायामपि सरलतया अस्ति, परन्तु विस्तरेण सर्वोपि विषयः उक्तः वर्तते। कथयति पूर्वमुक्तं नाम अनुपसर्गत्वात् सह सम्भावनायां लिङ् नाम स्यात् इत्यत्र सम्भावनायां लिङ् वर्तते। तस्याः अपि च सम्भावनायां लिङ् उपसंवादाशङ्कयोर्लिङ् इति पठितवचनेन इत्युक्तं खलु। उपसंवादाशङ्कयोश्च इत्यस्मिन् सूत्रे भाष्ये इदं वचनं पठितं वर्तते। उपसंवादाशङ्कयोश्च लिङ् इति वचनेन अत्र लिङ्लकारः विधीयते इति भावः। न तु साक्षात् उपसंवादाशङ्कयोश्च इत्यनेन सूत्रेण एव इति भावः। सम्भावनायां लिङ् इति उच्यते। तस्याः एव मूले पश्यन्तु, तस्याः एव नाम सम्भावनायाः एव विषयभूते भवने नाम सत्त्वे दौर्लभ्यप्रयुक्तं दौर्लभ्यं द्योतयन्नपि शब्दः स्यादित्यनेन सम्बध्यते। नाम दौर्लभ्यप्रयुक्तं नाम कर्तुः दौर्लभ्यप्रयुक्तं यद् दौर्लभ्यं वर्तते, दुर्लभस्य भावः दौर्लभ्यं, तादृशं दौर्लभ्यम् अत्र अपि शब्दः द्योतयन् अस्ति इति भावः। अतः सः अपि शब्दः स्यात् इत्यनेन क्रियापदेन सह सम्बध्यते। सर्पिषोऽपि स्यात् एवं खलु। तत्र षष्ठी कथं प्रयुक्ता वर्तते इत्येतस्मिन् विषये अपि अग्रे विचाराः वर्तन्ते। ते विचाराः अपि सन्ति द्रष्टव्याः। व्याख्याता कथयति तस्याः एव नाम सम्भावनायाः एव इत्यर्थः। अग्रे कथयति कर्तुः बिन्दोः दौर्लभ्यात्, कर्ता कः बिन्दुः, तस्य दौर्लभ्यात् भवनक्रियायां यद् दौर्लभ्यं, भवनं नाम सत्त्वं, भवनक्रियायां यद् दौर्लभ्यं, सत्त्वं नाम विद्यमानत्वं, दौर्लभ्यं तद्द्योतयन् अपि शब्दः स्यादित्यनेन सम्बध्यते इत्यर्थः। नाम स्यादित्यनेन तस्य सम्बन्धः अन्वयः वर्तते इति भावः। एवं खलु। यतः अन्वयः कुतः स्थापनीयः? क्रियायोगः खलु उत्पादनीयः। क्रियायोगः यदा भवति तदा एव अत्र उपसर्गत्वं प्राप्तं भवति। उपसर्गत्वं प्राप्तं भवति तदैव अत्र षत्वमपि प्राप्तं भवति। उपसर्गात् उक्तं खलु उपसर्गप्रादुर्भ्यामस्त्रियत्परः। षत्वं यदि प्राप्तव्यं भवति तर्हि उपसर्गसंज्ञायाः निषेधः वक्तव्यः भवति। तदर्थं कर्मप्रवचनीयसंज्ञायाः प्रवृत्तिः अत्र क्रियते। कर्मप्रवचनीयसंज्ञाया तु उपसर्गसंज्ञायाः बाधात् प्रकृते षत्वं न भवति। अतः सर्पिषोऽपि स्यात् इत्येव भवति इति भावः। एवं खलु। ततः उच्यते ननु सर्पिः एव कर्तृत्वेन अन्वेतु इत्यत आह सर्पिष इति। नाम कर्तृत्वेन सर्पिः एव कुतः अत्र अन्वयन्न भजते इति। अतः तत्रापि कथयति सर्पिष इति मूले पश्यामः। सर्पिषः इति षष्ठी तु अपि शब्दबलेन गम्यमानस्य बिन्दोः अवयवावयविभावसम्बन्धे। एषा सम्बन्धषष्ठी वर्तते भोः। कर्तरिषष्ठी नास्ति एषा। व्याख्याता कथयति सम्बन्ध इत्यनन्तरं वर्तते इति शेषः। एवञ्च सर्पिः अवयवबिन्दुदौर्लभ्य सर्पिरवयवबिन्दुदौर्लभ्यप्रयुक्तदौर्लभ्यवती बिन्दुकर्तृका सम्भावनविषयीभूता सत्ता इति बोधः। नाम उदाहरणस्य एवं रीत्या अत्र अर्थः अवगतः भवति। अग्रे कथयति इयमेवेति इति मूले अवलोक्यते। इयमेव अपि शब्दस्य पदार्थद्योतकता नाम इति। व्याख्याता कथयति बिन्दुदौर्लभ्यप्रयुक्तदौर्लभ्यद्योतकता एव इत्यर्थः। इयमेव अपि शब्दस्य पदार्थद्योतकता नाम अपि शब्दस्य पदार्थद्योतकता एषा एव वर्तते। का यावद्विवरणम् एतावता अस्माभिः कृतं तत्। यतोहि वयं तत्र पदार्थद्योत्ये गम्यमाने अपि इत्येतस्य उदाहरणं खलु पठन्तः स्मः। अतः पदार्थद्योतकत्वं नाम किं? पदार्थः इति प्रथमः एव अर्थः यः उक्तः सूत्रे तन्नाम किम् इति विषयः स्पष्टः खलु तत्र भवति।
वा न वा इत्यस्ति। ततः अग्रे उच्यते ननु कर्मप्रवचनीयेन अपि न अन्वयसत्वात् सर्पिषः द्वितीया स्यात् इत्यत आह। एवं खलु। द्वितीया कुतः न प्रयुज्यते? कुतः सर्पिषः स्यात् इति उच्यते? कथयति द्वितीया तु नेति मूले उच्यते द्वितीया तु नेयः प्रवर्तते कुत इत्यतः नाम तत्र कारणं किं? कुतः द्वितीया विभक्तिः न प्रवर्तते इत्येतत् सर्पिष इति मूले पश्यन्तु। सर्पिषः बिन्दुना योगो न तु अपिना इत्युक्तत्वात्। अत्र व्याख्याता कथयति सर्पिषः बिन्दुना एव योगः न तु अपिना इत्येवं सर्पिषः इति षष्ठी तु इत्यादिसन्दर्भेण उक्तत्वात् इत्यर्थः। एवं खलु। मूले पश्यन्तु तां पङ्क्तिं पुनः पश्यन्तु। तत्र उक्तं खलु सर्पिषः इति षष्ठी तु अपि शब्देन गम्यमानस्य बिन्दोः अवयवावयविभावसम्बन्धे। नाम अवयवावयविभाव नाम सर्पिषः बिन्दुः, सः अवयवः कस्य? सर्पिषः अवयवः। अतः अवयवावयविभावसम्बन्धं पुरस्कृत्य प्रकृते षष्ठी विभक्तिः भवति। सम्बन्धे षष्ठी भवति। सम्बन्धाः बहुविधाः भवन्ति खलु। यतः स्वस्वामिभावसम्बन्धः, अवयवावयविभावसम्बन्धः, प्रकृतिविकृतिभावसम्बन्धः, एतादृशः सम्बन्धः। अतः अत्र अयं षष्ठ्याः अर्थः वर्तते इति उच्यमानं वर्तते। सम्यक् कथयति कर्मप्रवचनीयद्योत्यसम्बन्धप्रतियोगित्वमेव कर्मप्रवचनीययुक्तत्वम् इति। नाम कर्मप्रवचनीयेन द्योत्यते यः सम्बन्धः द्योत्यसम्बन्धप्रतियोगित्वं द्योत्यसम्बन्धस्य यत् प्रतियोगित्वं वर्तते, प्रतियोगिरूपः अत्र बिन्दुः। एवं खलु। अनुयोगित्वं सर्पिषः मन्तव्यम् इति चिन्तयामि, द्रष्टव्यं। सम्बन्धप्रतियोगित्वमेव कर्मप्रवचनीययुक्तं। नाम तादृशसम्बन्धप्रतियोगित्वं कर्मप्रवचनीयत्वयुक्तं नाम कर्मप्रवचनीयत्वेन युक्तं वर्तते इति भावः। कथयति प्रकृते च अपि द्योत्यस्य उक्तसम्बन्धस्य बिन्दुरेव प्रतियोगी। एवं तदेव बिन्दुः प्रतियोगी वर्तते, न तु सर्पिः। सर्पिः प्रतियोगी नास्ति, सर्पिस्तु अनुयोगी वर्तते। एवं खलु। सामान्येन अवयवः यः अस्ति, सर्पिषः अवयवभूतः अत्र सर्पिषः बिन्दुः वर्तते। कथयति न तु सर्पिरिति भावः। सर्पिः तु अत्र प्रतियोगी नास्ति। कथयति तदेवं पदार्थद्योतकम् अपिम् उदाहृत्य सम्भावनद्योतकम् अपिम् उदाहरति। एवं तत्र पदार्थद्योतकम् अपिं वयम् एतावता उदाहरणत्वेन दृष्टवन्तः। किं? सर्पिषोऽपि स्यात्, अर्थात् सर्पिषः बिन्दुः अपि स्यात्। नाम सर्पिषः किञ्चित् मात्र भागः अपि स्यात् इति। तत्र तादृशं किञ्चित्त्वम् अपि न बोध्यते इति। अतः एतादृशे पदार्थार्थे विद्यमानस्य अपि इत्येतस्य कर्मप्रवचनीयसंज्ञा भवति इति भावः। सम्यक्। ततः अग्रे उच्यते किं? सम्भावनद्योतकम् अपिम् उदाहरति। पदार्थार्थस्तु अस्माभिः दृष्टः, पदार्थे तु अस्माभिः अपि प्रयुक्तः एव। तत्र पदस्य अर्थः पदार्थे साक्षात् अर्थः न स्वीक्रियते, परन्तु उक्तमेव खलु तत्र व्याख्यात्रा अर्थः उक्तः एव खलु। नाम पदार्थ इत्यस्य कोऽर्थः इति। तदेव नाम वाक्ये अप्रयुक्तस्य कस्यचित् भिन्नस्य पदस्य अर्थः अपि पदार्थः भवति इति। एवं खलु। वाक्यस्य
अर्थस्य स्पष्टतया बोधाय यदा कदाचित् एतादृशस्य पदस्य अध्याहारः क्रियते, येन नाम यत् पदं वाक्ये साक्षात् न प्रयुक्तं भवति, साक्षात् न उपयुक्तं भवति। अतः तादृश अध्याहृतस्य पदस्य अर्थः अपि पदार्थः उच्यते। यथा सर्पिषः अपि स्यात्, सर्पिषः कः स्यात् अर्थात् बिन्दुः स्यात्। बिन्दुः अत्र वाक्ये न प्रयुक्तं, परन्तु अध्याहारबलेन अत्र प्रयुज्यते। अतः तादृशे अर्थे अत्र अपि इति शब्दः प्रयुज्यते। इदानीं सम्भावनम् इति अग्रे पठ्यते अस्माभिः। तत्र अपि स्तुयाद् विष्णुमिति सम्भावनार्थे वर्तते इदम् उदाहरणम्। अपि च पूर्वं सम्भावनायां लिङ् इति उक्तं, क्व स्यात् इत्यत्र। तत्र लिङ् सम्भावनार्थे वर्तते, न तु अपि हि सम्भावनार्थे प्रयुक्तः वर्तते। अपिस्तु तत्र पदार्थे प्रयुक्तः वर्तते इति भेदः वर्तते। अतः सम्भावनायां तु पठितं पूर्वमेव अपि इति न शङ्कनीयम्। लिङ् च तत्र स्यात् इत्यत्र वर्तते, सम्यक् इति भेदः वर्तते। अस्तु, किं नाम सम्भावनं? तत्र शक्तेः उत्कर्षस्य अतिशयरूपेण कथनं सम्भावनम् इत्युच्यते। तत्र स्पष्टीभविष्यति, वक्ष्यते। अपि स्तुयाद् विष्णुम् इत्यस्य उदाहरणं मूले उक्तं खलु। परन्तु मूले इतोपि अयं विषयस्तु पठितः खलु अस्माभिः। द्वितीयातु नेति, सत्यं सत्यम्, अयं तु विषयः पठितः। मूले उक्तं खलु द्वितीयातु नेः प्रवर्तते सर्पिषः बिन्दुना योगः न तु अपि न इत्युक्तत्वात्। सर्पिषः बिन्दुना योगः वर्तते, अपि न तु इति तु नास्ति। अतः द्वितीया न प्रवर्तते, षष्ठी विभक्तिः एव अत्र भवति इति। तर्हि कर्मप्रवचनीयत्वस्य फलं, कर्मप्रवचनीयत्वस्य फलं भवति अपि इत्येतस्य कर्मप्रवचनीयत्वसम्पादनं, गतित्वस्य निरसनं, गतित्वापाये सति प्रकृते च षत्वन्न भवति, अन्यथा सर्पिषोऽपि षयात् भवति इति अनुपदमेव उक्तम्। अस्तु, इदानीं प्रकृतमनुसरामः। अपि स्तुयाद् विष्णुम् अग्रे गच्छति। सम्भावने लब्धि चेत् सिद्धा प्रयोगे इति लिङ् इति। नाम एतेन सूत्रेण अत्र लिङ् लकारः वर्तते। इदं च सूत्रमस्माभिः अग्रे पठिष्यते। सम्भावनपदं व्याचष्टे, नाम सम्भावनपदस्य अर्थं कथयति। किं सम्भावनमित्यादिना इति। मूले पश्यन्तु। सम्भावनं शक्त्युत्कर्षम् आविष्कर्तुम् अत्युक्तिः। नाम शक्त्युत्कर्षम् आविष्कर्तुं, नाम शक्तेः उत्कर्षस्य आविष्करणं कर्तुम् अथवा कथयितुं या अत्युक्तिः वर्तते, नाम अतिशयोक्तिः या वर्तते, सा अतिशयोक्तिरेव सम्भावनम् इत्युच्यते। एवं खलु, सम्भावनमित्यादिना उक्तमेव खलु। अपि स्तुहि, अपि स्तुयाद् विष्णुम् इति खलु उक्तम् इति उदाहरणमस्ति। अपि स्तुहि तु अग्रिमस्य अर्थस्य उदाहरणं वर्तते। एवं खलु। अतः तत्र अपि स्तुहि विष्णुं नैव, अपि स्तुयात् विष्णुम् इत्यस्य वस्तुतः अर्थः कः अवगन्तव्यः इत्यपि अस्ति विषयः। सः विष्णोः स्तुतिं कर्तुं शक्ष्यति वा? अत्र अत्युक्तिः वर्तते। विष्णोः स्तुतिः तथा सरला नास्ति भोः। यतोहि विष्णुः यः वर्तते सः तु
वाग्गोचरः न भवति, मनसा न दृश्यते। विष्णुः नाम व्यापकः ईश्वरः परमेश्वरः। अतः यः अगोचरः वर्तते न दृश्यते तस्य वाचा कथं वा अस्माभिः स्तुतिः कर्तुं शक्यते? के शब्दाः कानि किम् उपमानं तस्मै प्रदेयं? के शब्दाः तस्मै वक्तव्याः? अर्थात् आहत्य प्रकृते अतिशयोक्तिः वर्तते। तदेव व्याख्याता अर्थं कथयन्नस्ति। अवाङ्मनसगोचरं विष्णुम् अपि स्तूयात् स्तोतुं शक्तः इत्यर्थः। अत्युक्तिरियं नाम एषा अत्युक्ति नाम अतिशयोक्तिः वर्तते। कुतः? अवाङ्मनसगोचरस्य विष्णोः केनापि स्तोतुम् अशक्यत्वात् नाम तस्य स्तुतिः कर्तुमेव न शक्यते इति। सः तु एकः अनुभवगतः विषयः, अनुभवस्य विषयो भवति इति। एवं खलु कथयति? तत्र कर्मप्रवचनीयत्वे उपसर्गत्वबाधात् उपसर्गात् शृणोति सुपदि इति षत्पन्न। अत्रापि कर्मप्रवचनीयसंज्ञायां सत्याम् उपसर्गत्वबाधः भवति अपि इत्येतस्य, तस्मात् उपसर्गात् शृणोति सुपदि इत्यनेन षत्वं न भवति। अन्यथा अपिष्टुयाद् विष्णुम् इति अनिष्टं रूपं स्म भवति। एवं खलु अधुना अग्रे कथयति। अन्ववसर्गद्योतकम् अपिम् उदाहरति। अन्ववसर्गः इत्यस्य च अर्थः वक्ष्यते, कामचारः इति वक्ष्यते। उदाहरणमस्ति अपिस्तुहि। मूले उक्तं खलु अपिस्तुहि। कथयति स्तुहि वा न वा यथेष्टं कुर्वित्यर्थः। नाम यथेष्टं कुरु, यथा इच्छा अस्ति। इच्छा अस्ति चेत् स्तुतिं कुरु, इच्छा नास्ति चेत् स्तुतिं न कुरु, न कुरु। एवं खलु कथयति। अन्ववसर्गपदं व्याचष्टे। अन्ववसर्गः कामचारानुज्ञा इति। तत्र कामचारः अथवा कामचारस्य अनुज्ञा भवति। नाम इच्छापूर्वकतया कार्यकरणस्य अनुमतिदानं। नाम इच्छा अस्ति चेत् कुरु, नास्ति चेत् न कुरु। अनुज्ञा नाम अनुमतिदानविशेषः। एवं खलु कथयति। प्रैषादिसर्गगरः समुच्चयेषु इति लोट्। एतत् सूत्रमग्रे पठिष्यते, तेन अत्र लोट् विधीयते। क्व? स्तुहि इत्यत्र। एवं खलु। अतः अन्ववसर्गस्य इदम् उदाहरणम् अत्र भवति। ततश्च गर्हार्थः, अन्तिमः अर्थः वर्तते खलु सूत्रे, गर्हार्थः। तद्विषये कथयति। किं? गर्हाद्योतकम् अपिम् उदाहरति। किम्? अपि स्तुयात् वृषलमिति। गर्ह नाम निन्दा। एवं खलु इत्यस्ति। मूले उक्तं खलु दिग्देवदत्तम् अपि स्तुयात् वृषलं गर्ह। गर्हायान् लडबिजात्वोः इति लटं बाधित्वा परत्वात् अन्तरङ्गत्वात् च सम्भावनायां लिङ्। अत्र वृषलस्य निन्द्यत्वात् तत्स्तुतेः निन्द्यत्वं गम्यमानम् अपि शब्दः द्योतयति। दिग्देवदत्तम् इति तदनुवादः। दिग्देवदत्तम् अपि स्तूयात् वृषलं, वृषलस्य स्तुतिं करोति इति। वृषलः गुणहीनः भवति, अतः तस्य स्तुतिः कुतः कर्तव्या इति अत्र विवक्षा भवति। यदि तस्य स्तुतिं करोषि तर्हि नेदं सम्यक् इति अत्र भावः भवति। अतः गर्हार्थः अत्र भवति। अन्तिमः अर्थः तु न खलु एषः, समुच्चयार्थः इतोपि अवशिष्टः वर्तते। अतः सः अर्थः अपि द्रष्टव्यः वर्तते। तं च अर्थं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अग्रिमे पाठे अस्मिन् सूत्रे प्रदत्तम् अन्तिमम् अर्थमादाय अग्रे पठिष्यामः। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे 17 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।